हरि ओम पद्मावती श्लोकं वदतु। उत्सृज्य सर्वतः संगम विज्ञानार्जितं स्थितिः वैयासकेर्जहौ शिष्यः गंगायां सकलेवरं नोत्तम श्लोक वार्तानां जिशतां तत्कथामृतं स्यात्संभ्रमोऽन्तकालेऽपि स्मरतां तत्पदाम्बुजं तावत् कलिर्न प्रभवेत् प्रविष्टोऽपीह सर्वतः यावदीशो महान् उर्व्याम् आभिमन्यव एकराट् अभूत्। षट् यस्मिन् हाँ यस्मिन् अहनि तद्वक्तव्यम्। यस्मिन् अहनि यर्हि एव भगवान् उत्ससर्जगाम् तदेव यः अनुवृत्तः असौ अधर्म प्रभवः कलिः। कदा नो उर्व्यां कलिः प्रविष्टः। कदा यद्यपि अयं परीक्षित राजा कलिं निगृहीतवान् अथापि तत्पूर्वं कलिः प्रविष्टवान् इत्युक्तम्। कदा कलिः प्रविष्टवान् इति चेत् यदा भगवान् श्रीकृष्णः वैकुण्ठं प्रति प्रस्थितः तदानीं कलिः समागतः। यस्मिन् अहनि यर्हि एव तदेव उच्यते। यस्मिन् अहनि यस्मिन् दिने अर्थात् यस्मिन् अहनि इत्यस्य यस्मिन् अहनि तदा कलेः प्रवेशः। यर्हि अर्थात् यस्मिन्नेव क्षणे यस्मिन्नेव दिने गां पृथिवीं तत्याज कः हरिः भगवान् गां उत्ससर्ज तत्याज विसृज्य गतवान् अंतर्धानं प्राप्तवान् तदैव इह असौ अधर्म प्रभवः कलिः अनुवृत्तः। अधर्मेण जातः अयं कलिः असौ अनुवृत्तः समागतः इत्यर्थः। तदुक्तम्। तावदेव तत्र विशेषः विचारः नास्ति। यस्मिन्नहनि यर्ह्येव भगवान् उत्ससर्जगां तदैव यः अनुवृत्तः असौ अधर्म प्रभवः कलिः। अनुवृत्तः इत्यस्य प्रविष्टः अधर्म प्रभवः इत्यस्य अधर्मात् प्रभवः इति न विग्रहवाक्यम्। अधर्मस्य प्रभवः अधर्मस्य उत्पत्तिस्थानम् इत्यर्थः। अधर्मस्य कारणम् इत्यर्थः। अधर्मस्य कारणं कः कलिः सः तदानीं प्रविष्टः इत्यर्थः। अधर्मेणैव अयं कलिः समुत्पन्नः इति नार्थः। यदा कलिः आविष्टः प्रविष्टः तदानीं सर्वत्र अधर्मस्य उत्पत्तिः जाता इत्यर्थः। नानुद्वेष्टि कलिं सम्राट् सारंग इव सारभुक् कुशलानि आशु सिद्ध्यन्ति नेतराणि कृतानि यत्। सारंगः नानुद्वेष्टि ननु अधर्मस्य कारणीभूतं कलिं अयं कः अयं परीक्षित राजा कुतो वा पूर्णरूपेण हननं न अकरोत्। कुतो वा कलिं न जघान। यदि कलेः निग्रहं कृतवान् अनन्तरं तस्य अवकाश स्थित्यर्थं वासार्थम् अवकाशं ददौ कुतः कलेः पूर्णरूपेण हननं न कृतवान् कुतः कलिं न निहतवान् कुतः इति चेत् तदुच्यते इदानीं नानुद्वेष्टि कलिं सम्राट् सारंग इव सारभुक्। अयं सम्राट् कलिं न अनुद्वेष्टि इत्युक्तम्। कलिं प्रति अयं द्वेषं न स्वीकृतवान्। अन्यस्य निग्रहं कदा कुर्मः वयं यस्मिन् पुरुषे अस्माकं द्वेषः वर्तते
तं पुरुषं वयं अन्मः। एवं किल, तं पुरुषं वयं मारयामः। यस्मिन् पुरुषे द्वेषः एव नास्ति, तं पुरुषं कुतो वा वयं मारयामः। अत एव परीक्षित राज्ञः कलिं प्रति द्वेषः एव नासीत्, नानुद्वेष्टि। तदेव उच्यते, नानुद्वेष्टि कलिं सम्राट् न अनुद्वेष्टि। सारंग इव सारभुक्। सारंगः, सारंगः इत्यस्य अर्थः कः? सारंगः नाम मधुकरः इत्यर्थः। मधुकरः इत्यस्य भ्रमरः। यथा भ्रमरः सारभुक् भवति, यथा मधुकरः सारभुक् केवलं मधुररसं स्वीकरोति, सारग्राही भवति। तद्वदेव अयं सम्राट् कलिं न अनुद्वेष्टि। तदेव उच्यते, कुशलानि आशु सिद्ध्यन्ति नेतराणि कृतानि यत्। कुशलानि अर्थात सुकृतानि, कुशलानि सुकृतानि आशु सिद्ध्यन्ति। सुकृतानि शीघ्रमेव फलं प्रयच्छन्ति। नेतराणि इतराणि पापानि कृतानि पापानि यदि पापं वयम् आचरामः तत् शीघ्रमेव फलं न ददाति इति इयं प्रसिद्धा काचिदियं मुक्तिः। अर्थात् पुण्यानि पुण्यानि आशु शीघ्रमेव पुण्यानि अल्प अनुष्ठान मात्रेण पुण्यानि सिद्ध्यन्ति। अर्थात् महाफलं कलियुगे प्रयच्छति। उत्तरं लब्धं वा त्रिविक्रमः? हरि ओम्। ज्ञातं वा? अत्र कलिः अधर्मस्य कारणं। एवं मम तत्र निग्रहकः चिह्नः आसीत्। कलिः अधर्मस्य कारणं कः? कलिः। एवञ्च कलेः निग्रहं कुतः न कृतवान्? पूर्णरूपेण कलेः हननं न कृतवान् कुतः? अयं राजा यदि कलेः निग्रहः भवति अर्थात् तस्य मरणं भवति तर्हि कुत्रापि अधर्मस्य उत्पत्तिरेव न भवति किल। तथा करणीयमासीत्। तद्विहाय कलिं प्रति उक्तवान्। किम् उक्तवान्? तत्र वासं करोतु, पञ्चस्थलानि दत्तानि, तत्रैव वासं करोतु, मम साम्राज्यकाले मम अधिकारावधौ अन्यत्र कुत्रापि तव स्थितिर्न भवेत् इत्येव उक्तवान्। एवं कुतः इति चेत् तदेव उच्यते, नानुद्वेष्टि कलिं सम्राट्। कलिम् अयं राजा न अनुद्वेष्टि, तस्मिन्नुपरि द्वेषं न करोति। कुतः न करोति? तस्य हननं करणीयमासीत् किल, दुष्टः किल, अधर्मस्य कारणं किल सः इति चेत् न तथा। कलिः अस्माकम् उपकारं करोति। किम् उपकारं करोति इति चेत्, यदि कलिः भवति अर्थात् कलियुगः यदि भवति तर्हि अस्मिन् कलियुगे अस्माभिः यत्किञ्चित् सत्कर्म क्रियते तस्य सत्कर्मणः अत्यधिकं फलं शीघ्रमेव आगच्छति। अतः अयं लाभो वर्तते कलियुगस्य।
कृतयुगे विद्यमानाः जनाः कलियुगे पुनः अवतरितुम् इच्छन्ति। कुतः? शीघ्रमेव महत्पुण्यं सम्पादयितुं कलियुगे अस्माकं शक्तिर्भवति, सामर्थ्यं भवति, अस्माकम् आनुकूल्यं भवति इति दृष्ट्या कलियुगे अवतरितुं कृतयुगीयजनाः इच्छन्ति इति उक्तं तत्र तत्र। अतः एवञ्च पुण्यसम्पादनार्थं यद्यपि पापस्य कारणं भवति अन्यानां कृते, सुकृतानां कृते, सज्जनानां कृते अयं कलिः उपकरोति। यत्किञ्चित् यदि पुण्यं समाचर्यते अस्माभिः तस्य पुण्यस्य महत्फलम् आशु एव उपलभ्यते। अतः सज्जनानां कृते अयं कलिः उपकरोति। अतः परीक्षित् वदति सज्जनानां कृते महदुपकारं करोति अयं कलिः, कुतो वा तदुपरि मम द्वेषः। केषां प्रति अपकारं करोति कलिः? असज्जनानां, दुष्टानां, दैत्यानां कृते कलिः अधर्मस्य कारणं भवति। तैः अधर्मः आचर्यते, एवञ्च तैः महत्पापं तेषाम् उपलभ्यते। एवञ्च सज्जनानां विषये सः महदुपकारं करोति। अतः कथं वा अहं तस्मिन् उपरि द्वेषं करोमि, तदुपरि कुतो वा मम द्वेषः इति नानुद्वेष्टि कलिं सम्राट् सारंग इव सारभुक् तदेव उक्तम्। मधुकरः वर्तते। मधुकरः किं करोति? पुष्पेषु अन्यान्य वस्तूनि भवन्ति, परन्तु अयं मधुकरः भ्रमरः किं करोति? केवलं तत्र विद्यमानं मधु केवलं सङ्गृह्णाति। यथा तद्वदेव कलिः अधर्मस्य कारणं वर्तते ज्ञातं, परन्तु कलिः सज्जनानां कृते पुण्याचरणवेलायां यदि पुण्यं समाचर्यते अल्पस्यापि पुण्यस्य महत्फलं ददाति, तस्य कारणं भवति। अतः यदस्माकम् आनुकूल्यं वर्तते तत् स्वीकृत्य अस्माभिः कार्यं करणीयम्। अतः कलिं न द्वेष्टि परीक्षित् इत्युक्तम्। तदेव उक्तं कुशलानि आशु सिद्ध्यन्ति नेतराणि कृतानि यत्। कुशलानि इति उक्तं। कुशलानि इत्यस्य सुकृतानि, सज्जनैः कृतानि सुकृतानि पुण्यानि कर्माणि आशु सिद्ध्यन्ति। आशु बहुफलं बहुफलं प्रयच्छन्ति। पुण्यकर्माणि शीघ्रमेव कलियुगे अत्यधिकं फलं प्रयच्छन्ति। कृतानि नेतराणि यत् इति उक्तम्। इतराणि पापानि कृतानि न शीघ्रं पुण्यं न सुकृतफलं न प्रयच्छन्ति। अतः कुशलानि सत्कर्माणि आचरितानि सत्कर्माणि शीघ्रमेव बहुफलं प्रयच्छन्ति किल। अतः कलियुगस्य उपरि परीक्षित् राज्ञः द्वेषः नास्ति इति उक्तम्। एतत् सम्यक् अवधार्यं। ज्ञातं वा? कलिं कुतः न निग्रहीतवान् परीक्षित् राजा? यदि कलेः मरणं भवति तर्हि किं भवति? कृतयुगस्य अवतरणं भवति। यदि कृतयुगस्य अवतरणं भवति तर्हि सज्जनानां महत्पुण्य अल्पे काले महत्पुण्यं सम्पादयितुं न शक्यते सज्जनानां। ध्यानादिकं विशेषरूपेण कार्यं भवति। अतः एवं विचिन्तयतु। कृतयुगे
हिरण्यकशिपुः आसीत्। कति वत्सरपर्यन्तं सः तपः आचरितवान्? 10,000 वर्षपर्यन्तं तपः कृतवान् इति वर्तते। यदि कलियुगे 50 वर्षाणि यदि तादृशं तपः यदि समाचर्यते तर्हि तेन यद्यदुपलब्धं तत्सर्वम् इदानीम् अत्र प्राप्तुं शक्यते। अतः कलियुगस्य इदमानुकूल्यं वर्तते इति उक्तम्। नानुद्वेष्टि कलिं सम्राट् सारंग इव सारभुक् कुशलानि आशु सिद्ध्यन्ति नेतराणि कृतानि यत् किन्तु बालेषु शूरेण कलिना शूरभीरुणा अप्रमत्त प्रमत्तेषु यो वृको नृषु वर्तते इति उक्तम्। किन्तु इतोपि उदास्ते किन्तु इति उच्यते। अर्थात् यदि कलियुगे पापम् आचरन्ति किल पापानि आशु न सिद्ध्यन्ति किन्तु महत्पापं यदि क्रियते तथापि स्वल्पमेव फलं प्रददाति। महत्पापमपि अत्यधिकं फलं न प्रददाति कलियुगे। एवं वर्तते। किन्नु बालेषु शूरेण कलिना शूरभीरुणा अप्रमत्त प्रमत्तेषु यो वृको नृषु वर्तते इति वर्तते। द्वेषाभावे किं तत्र स्निग्धो न किं तु उदास्ते इत्याह। एवञ्च द्वेषः नास्ति तदुपरि द्वेषः नास्ति। द्वेषाभावे किं तन्न स्निग्धः न किम्। एवं चेत् द्वेषः यदि नास्ति तर्हि कलेरुपरि किं स्नेहः वर्तते प्रीतिर्वर्तते वा राज्ञः इति चेत् न किन्तु उदास्ते उदासीन भावेन वर्तते इत्यर्थः। कलेः उपरि परीक्षित राज्ञः किं वर्तते उदासीनता वर्तते। स्नेहः वर्तते वा न वर्तते। द्वेषः वर्तते न आचार्य वर्तते। कृपया एकवारं श्लोकं पठतु। तत्र द्विविधपाठः वर्तते। किन्नु बालेषु शूरेण कलिना शूरभीरुणा किन्नु बालेषु शूरेण कलिना शूरभीरुणा अप्रमत्त प्रमत्तेषु यो वृको नृषु वर्तते इति नास्ति वा? किमु इति वर्तते वा? किन्नु इति वर्तते। किमु बालेषु शूरेण इति वर्तते वा? किन्नु इति वर्तते वा? किम्नु समीचीनं। किम्नु इत्युक्ते संशयः अथवा प्रश्नः तत्र किम्नु तदेव। आम् आम् अस्माकं ग्रन्थे तदेव वदामि इदानीं। धर्मज्ञानादिकं वृणोति आवृणोति। तत्र कलिना किं नु भवेन् न किमपि तेन कलिना किन्नु भवेत् किन्नु भवेत् इत्यर्थः। तेन कलिना किन्नु what will happens
तेन कलिना किन्नु भवेत् तेन यदि कलिः अत्र भवति चेदपि तेन कलिना किन्नु भवति न किमपि भवति कथं भूतेन बालेषु अधीरेषु शूरेण धीरेषु भीरुणा इति वर्तते धीरेषु भीरुणा यः प्रमत्तेषु नृषु अप्रमत्तः स्वयं सावधानः वृक इव वर्तते इति अत्र दृष्टान्त बाहुल्यं भवति अत्र अत्र दृष्टान्त बाहुल्यं प्रयुक्तं वर्तते तत्र किं किम् उच्यते इदानीं इदानीं कश्चन शूरः वर्तते इति तद्विचारः उच्यते अत्र तदेव उच्यते इदानीम् अयं कलिः किं करोति दुर्बलेषु अयं कलिः शौर्यं प्रदर्शयति दुर्बलेषु शौर्यं यः बलिष्ठः वर्तते बलवान् वर्तते तं दृष्ट्वा भयं प्राप्नोति यः धर्माचरणं न करोति तदुपरि वृकः इव तदुपरि सः उत्क्षिपति सः तदुपरि सः शीघ्रमेव तान् आक्रमति अतः अयं वर्तते कलिः बलहीनः मन्दः पौरुषहीनः एवञ्च तदुपरि अस्माकं पौरुषं कुतः इति भावनया परीक्षित राजा कलिं विसृष्टवान् तं तस्मिन् विषये उदासीनं कृतवान् इत्यर्थः तदेव उच्यते अनेन कलिना किन्नु भवेत् न किमपि भवति कथं भूतेन कलिना अयं कीदृशः वर्तते कलिः इति चेत् बालेषु अधीरेषु शूरेण यस्मिन् बलं न भवति तत्र दुर्बलेषु विषये शौर्यं प्रकाशयति बालेषु अधीरेषु शूरेण धीरेषु यः धीरः वर्तते यः बलवान् वर्तते बलिष्ठो वर्तते तस्मिन् विषये भीरुः भवति तत्र भयं प्राप्नोति तद्विषये एवञ्च यः प्रमत्तः वर्तते अधर्माचरणं करोति तस्मिन् विषये वृकः इव तस्मिन् विषये सः आक्रमति यः अप्रमत्तः वर्तते यः धर्मेषु विषयेषु जागृतो वर्तते तद्विषये किमपि कर्तुं न शक्यते पौरुषहीनः सः एवञ्च धर्माचरणयुक्तानां प्रबलानां धर्मिष्ठानां विषये कलिः किमपि कर्तुम् असमर्थः दुर्बलानां विषये एव आक्रमणं वृकः इव आक्रमणं करोति अधर्मयुक्तानां अधर्माचरणसक्तानां विषये एव आक्रमणं करोति चेत् मम का हानिः यैः अधर्मः आचर्यते तेषाम् अवश्यं फलं भवेदेव
अतः कलेः निग्रहं कुतो वा अस्माभिः करणीयम् इति राजा चिन्तयति। समीचीनं किल? समीचीनं किल? अयं राजा कथं चिन्तयति? अयं राजा वदति, यैः अधर्माचरणं क्रियते, ये दुष्टाः वर्तन्ते, तेषु विषये कलिः पौरुषं प्रदर्शयति। प्रदर्शयतु नाम यैः धर्माचरणं क्रियते, एवञ्च धर्मेणैव ये बलिष्ठाः वर्तन्ते, बलशालिनः भवन्ति धर्माचरणेनैव, तद्विषये कलिः किमपि न करोति। एवञ्चेत् कलेः उपरि मम कुतो वा द्वेषः, कुतो वा अहं निग्रहं करोमि? यदि यः कोऽपि सज्जनानां कृते अपकारं यः करोति तर्हि राज्ञां द्वेषः भवति। अधर्मिष्ठानाम् उपरि यदि आक्रमणं करोति कश्चन पुरुषः तर्हि भवतु इत्येव उदासीनतां प्राप्नोति। तथैव किल? इदानीम् आरक्षकाः सन्ति, पोलीस् वर्तन्ते, किं कुर्वन्ति? ये अधर्मिष्ठाः अर्थात् ये पापाचरणयुक्ताः तेषाम् उपरि ते किमपि कुर्वन्ति, दण्डं विधास्यन्ति। तैः अधर्माचरणं कृतम्, अबद्धं कृतं, स्तेनादिकं कृतम्, अतः दण्डं प्रयच्छन्तु। ये सज्जनाः वर्तन्ते किमपि न कुर्वन्ति तेषां समीपमेव न आगमिष्यन्ति पोलीस् जनाः। एवं चेत् तेषां विषये अस्माकं क्रोधः कुतः, द्वेषः कुतः? तद्वदेव अयं कलिः किं करोति? ये धर्माचरणयुक्ताः धर्मशीलाः वर्तन्ते, तेन धर्माचरणेन बलिष्ठाः वर्तन्ते, तद्विषये अयं कलिः किमपि न करोति। ये पापाचरणसक्ताः पापिनः वर्तन्ते तद्विषये कलिः यत्किमपि कर्तुं शक्नोति। वृक इव तान् आक्रमति। आक्रमतु नाम अस्माकं का हानि? तैः यत्कृतं तत्फलं ते भुञ्जन्ति, तत्फलं भुञ्जते किल? भवतु इत्येव अयं परीक्षित राजा उदासीनतां प्राप्तवान्, अर्थात् उदास्ते इति उक्तवान्। अतः कलेः निग्रहं न कृतवान्। अत्यन्तं समीचीनं वर्तते तस्य आलोचना। अपि च एवम् एकं कारणम्, अपरं कारणं किम्? यदि कलियुगः भवति, कलियुगे यत्किञ्चित् धर्माचरणम् अति अल्पमपि यदि क्रियते तर्हि महत्फलं शीघ्रमेव प्राप्नोति। एवञ्च आनुकूल्यमपि वर्तते, प्रतिकूलता नास्ति। एवञ्च कलेः मारणं कुतः, कलेः हननं कुतः? नैव हनिष्यामि, नैव हन्मि इति सः त्यक्तवान्। कुशलान्याशु सिद्ध्यन्ति नेतराणि कृतानि यत् किन्नु बालेषु शूरेण कलिना शूरवीरुणा अप्रमत्त प्रमत्तेषु यो वृको ऋषि वर्तते। उपवर्णितमेतद्वः पुण्यं पारीक्षितं मया वासुदेव गतोपेतम् आख्यानं यदवुच्यत। आचार्य, नमः। किं नु बलेषु शूरेण एतस्य श्लोकस्य अन्वयं पश्यामः? कृपया, अहं न अवगच्छामि। अत्यन्तं सरलं वर्तते, सुलभं वर्तते। किन्नु इति वर्तते। किन्नु बालेषु तेन कलिना शूरेण किन्नु भवेत् इत्यर्थः। भवेत्, भवेत् स्थापनीयम् अत्र। बालेषु तेन कलिना किन्नु भवेत्, न किमपि भवति। तदेव उच्यते। बालेषु अर्थात् अधीरेषु शूरेण, अधीरेषु विषये शूरेण किं कर्तुं शक्यते? धीरेषु विषये
भीरुः किं करोति भीरुणा किं शूरभीरुणा इति वर्तते शूरभीरुणा इत्यस्य अर्थः कः शूरेण बालेषु अधीरेषु शूरेण किं शूरभीरुणा अर्थात धीरेषु अत्यन्तं भयग्रस्तेन कलिना अत्यन्तं भयग्रस्तेन कलिना किम् इति उक्तम् भीरुणा किं यः प्रमत्तेषु अप्रमत्तः स्वयं अप्रमत्तः वृकः इव प्रमत्तेषु नृषु यः अप्रमत्तः वृकः इव वर्तते अप्रमत्तः सावधानः वृकः इव अयं कलिः प्रमत्तेषु नृषु वर्तते यः प्रमत्तः वर्तते ये जनाः प्रमत्ताः वर्तन्ते अर्थात् अधर्माचरणशीलाः वर्तन्ते तेषु विषयेषु अयम् अप्रमत्तः सन् सदा जागरूकः सन् कलिः तान् वृक इव आक्रमणं करोति अप्रमत्तः इति कलेः विशेषणम् एवम् अप्रमत्तः अस्माकं पुस्तके नृपः वृकः इव इति राष्ट्रभाषायां लिखितम् वृकः तदेव वृकः इव इति न लिख्यते आमां नृपः नैव इति महाराज परीक्षित् वृकः विषये इति नास्ति वा अत्र अनुवादः The king was powered like a tiger and took care for the foolish careless persons. एवमपि भवति तदपि अप्रमत्तः वृकः प्रमत्तेषु नृषु यः वर्तते इति अन्वयः यः अप्रमत्तः वृकः अर्थात् जागृतः कलिः प्रमत्तेषु नृषु यः ये जनाः पापाचरणशीलाः वर्तन्ते तेषु विषयेषु सः वृकः इव वर्तते he is like a fox किन्तु अस्माकं पुस्तके अप्रमत्तः इति नृपस्य विशेषणम् King was powerful like tiger. परन्तु अत्र इदानीं नृपस्य विषये एव उच्यते इदानीं परीक्षित राजा कुतः कलिं न निगृहीतवान् इति प्रश्नः अतः एतद् वक्तव्यं तदपि भवति अप्रमत्तः नृपः कश्चित् प्रमत्तेषु विषयेषु यथा दण्डं प्रदास्यते तद्वदिव अयं कलिः अपि दण्डं प्रदास्यति इति वक्तव्यं भवति परन्तु अत्र स्वारस्यं किं नाम वृकः किं करोति वृकः सर्वदा झटिति आक्रमणं करोति प्रमत्तेषु विषयेषु आचार्य वृकः तु वुल्फ् भवति न टाइगर अत्र टाइगर यथा वृकोदरः नाम भीमस्य टाइगर इत्युक्ते व्याघ्रः वृकः नाम टाइगर तत्र व्याघ्रस्य न उपयुक्तः नैव भिन्न एतत् समीचीनं भवति वृकः इति समीचीनं भवति वृकः सर्वदा स्वकीयं यतः वृकस्य बहु खादनेनापि तृप्तिः न भवति सर्वत्र आहारार्थम् अटन्नेव भवति यावदुपलभ्यते तत्सर्वं स्वीकरोति यः जागरूकः न भवति शीघ्रमेव तत्र गत्वा तं स्वीकरोति
परन्तु अयं वृकः सर्वदा न प्रमत्तः अप्रमत्तः जागरूकः अयं भवति अजागरूकाणां विषये आक्रमणं करोति हा, हा, पशूनां कृते सः हा, सर्वदा जागरूकः हा, तस्य ये एवं लक्ष्य हम्म। एवम् आगतवान् अतः पाप पापिनः ये वर्तन्ते तेषां विषये अयं कलिः वृकः एव वर्तते यतः ते मार्गभ्रष्टाः ते कुत्र गन्तव्यम् इति न जानन्ति इतस्ततः पर्यटन्ति अतः तान् एकाकिनः भवन्ति अर्थात् भगवत्कृपाहीनाः भवन्ति पापाचरणेन तदानीं किं करोति वृकः झटिति तेषाम् उपरि आक्रमणं करोति तथा यदा कश्चन हरिणः तत्र समूहात् निरास्तः आसीत् निवृत्तो भवति आगच्छति मातरं विहाय अन्यत्र गच्छति तदानीं झटिति आक्रमणं यथा करोति तद्वदेव अयं कलिरपि भगवत्सहायहीनं पुरुषं दृष्ट्वा झटिति तदुपरि आक्रमणं करोति समीचीनं वर्तते सर्वं व्यासस्य वाक्यं वेदव्यासस्य वाक्येषु अतीव महत्त्वं वर्तते अत्यन्तं नैपुण्यं भवति बहवः विचाराः तत्र दुर्गोचरीभूताः भवन्ति हरे नमः श्रीकृष्णार्पणमस्तु धन्यवादः आचार्य।